अभिवादये। अयमहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम्। एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ प्रमुखवार्ताः। चिरं रात्रौ नीदरलैंड्स् देशं प्राप्तः प्रधानमन्त्री नरेन्द्र मोदी। तावदद्य तत्रत्य किङ्ग् इति विलेम् अलेक्जेण्डर् इत्यमुना अथ प्रधानमन्त्रिणा रॉबर्ट् जेटन् इत्यमुना कुर्यात् मेलनं। तत्र सेमीकंडक्टर, एआई, ग्रीन हाइड्रोजन इत्यादिषु सामिप्रवाहक कृत्रिम बुद्धिमत्तादि क्षेत्रेषु संभवन्ते महत्वपूर्णाः सन्धयः। प्रधानमन्त्री नरेन्द्र मोदिनः नीदरलैंड्स् देशे अभवत् भव्यं स्वागतम्। प्रधानमन्त्री मोदिनं वीक्ष्य मोदेन मुदितः अभिभूतः च अभवत् भारतीय समुदायः। मोदी मोदी इत्युच्चोद्घोषैः अभवत् गुञ्जायमानं द हेग इति स्थानम्। केन्द्रीय गृहमन्त्री अमित शाह अद्य कुर्यात् गुजरात यात्रां। तत्र विभिन्न कार्यक्रमेषु प्रतिभागितामपि असौ कुर्यात्। गान्धीनगर लोकसभा क्षेत्रस्य विकासकार्याणां च प्रगतेः अपि कुर्यात् गृहमन्त्री तत्र समीक्षाम्। चीनदेशेन सह संयुक्तराज्यामेरिका देशस्य विमाननिर्माण्याः बोइंग इत्येतस्याः बृहान् विमाननव्यापारः 200 एयरक्राफ्ट इति विमानानि क्रीणीयात् तावत् चीनदेशः। तत्र ट्रम्प इत्यनेन अयं सन्धिः समुद्घोषितः ऐतिहासिकः। अंडर 17 बॉक्सिंग चैंपियनशिप इति 17 वयोवर्षीयेभ्यः अधो वयोवर्षीयाणां प्रतियोगितायां भारतस्य भद्रं प्रदर्शनं। युवमुष्टिक्रीडकेन स्वर्णद्वयं समेत्य 17 पदकानि समर्ज्य स्वाभियानाय विहिता इति श्रीः। अध वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी पंच देशानां स्वयात्रायाः प्रथमे चरणे नीदरलैंड्स् देशं प्राप्तः। एम्स्टर्डम इत्याख्ये विमानपत्तने नीदरलैंड् देशस्य विदेशमन्त्री टॉम बेरेंट्सन इत्यसौ तस्य स्वागतं कृतवान्। हेग इत्याख्ये नगरे भारतीयसमुदायेन सांस्कृतिककार्यक्रमैः साकं प्रधानमन्त्रिणः भव्यम् अभिनन्दनं कृतम्। अवधातव्यमस्ति यत् प्रधानमन्त्री मोदी नीदरलैंड देशस्य प्रधानमन्त्रिणा रॉबर्ट् जेटन् इत्येतेन समं द्विपक्षीयां वार्तां साधयेत्। अथ तत्रत्य किङ्ग् विलेम् अलेक्जेण्डर् इत्यमुना साकमपि मेलनं कुर्यात्। अत्रावधौ सेमीकंडक्टर, आर्टिफिशियल इंटेलिजेंस, ग्रीन हाइड्रोजन इत्यादिषु महत्वपूर्णविषयेषु चर्चा अथ हस्ताक्षरकार्यं सम्भाव्यते। नीदरलैंड देशः भारतस्य प्रमुखः व्यापारिकः अथ निवेशपरः सहयोगी देशः अस्ति। नीदरलैंड देशस्य यात्रानन्तरं प्रधानमन्त्री मोदी स्वीडन, नॉर्वे, इटली इत्येतेषां देशानामपि यात्रां कुर्यात्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः नीदरलैंड देशस्य द हेग इत्याख्ये स्थले भव्यं स्वागतम् अभवत्। प्रधानमन्त्रिणः स्वागतं कलाकारैः पारम्परिकशास्त्रीयनृत्येन समं कृतम्। एतस्मिन् अवसरे प्रभूतसंख्यायां भारतीयसमुदायस्य जनाः प्रधानमन्त्रिणः स्वागतार्थं वसतिगृहस्य परिसरे पङ्क्तिबद्धाः अभवन्। द हेग इत्यत्र डच कलाकारैः प्रधानमन्त्रिणः स्वागते रागदुर्गायाम् आधारिता प्रस्तुतिः प्रदत्ता। साधोराम अनुपमबानी इत्येतस्यां प्रस्तुत्यां ये कलाकाराः सम्मिलिताः अभवन् तेषु कोलिन मेजर, कोरा गिरित वेनबोस, सत्यकाम मोहकम सिंह, हेइको दिजगर इत्येताः सम्मिलिताः अभवन्। तावत् प्रधानमन्त्रिणा एषा प्रस्तुतिः श्लाघिता अथ कलाकाराणाम् उत्साहवर्धनमपि विहितम्।
पञ्चदेशानां यात्रायाः प्रथमे चरणे प्रधानमन्त्री नरेन्द्र मोदी यदा शुक्रवासरे संयुक्त अरबामीरात देशं सम्प्राप्तवान् तदा एतस्य देशस्य राष्ट्रपतिः शेख मोहम्मद बिन जायेद अल नहयान इत्यसौ विमानपत्तनस्थानके स्वागतं विहितवान्। अत्रावसरे प्रधानमन्त्रिणे नरेन्द्र मोदिने गार्ड ऑफ ऑनर इत्येतत् सम्माननमपि प्रदत्तं गतम्। प्रधानमन्त्री नरेन्द्र मोदी ताः सर्वाः सूचनाः निराकृतवान् यत्र उल्लेखः आसीत् यत् प्रशासनं विदेशयात्रायां करशुल्कम् अथ उपकरशुल्कं प्रवर्तयिष्यति। प्रधानमन्त्री मोदी स्वीये एक्स इत्याख्ये जनसञ्चारपटले लिखितवान् यत् एताः सर्वाः सूचनाः निराधारभूताः असत्याः अथ भ्रामकतथ्ययुताः सन्ति। विदेशयात्रायाः प्रतिषेधे प्रश्नचिह्नः एव न उत्थापयितुं शक्यते। पञ्चदेशानां यात्रायाः प्रथमे चरणे प्रधानमन्त्री नरेन्द्र मोदी संयुक्त अरबामीरात देशस्य यात्रां कृतवान्। अत्रावधौ उभयोः देशयोः मध्ये नैकेषु ऐतिहासिकसहमतिज्ञापनपत्रेषु हस्ताक्षराणि जातानि। अनेन हि उपक्रमेण देशस्य सुरक्षोर्ज अर्थव्यवस्थाक्षेत्रेभ्यः साहाय्यं मिलिष्यति इति सम्भाव्यते। तावदुभयोः देशयोः मिथः सामरिकसुरक्षासहयोगस्य प्रारूपगतेन सहमतिपत्रेण सममेव ऊर्जा सुरक्षा विषयं समाश्रित्य $5 अर्ब मितस्य निवेशः सम्मिलितः अस्ति इति। एतेन साकमेव महत्त्वपूर्णं रणनीतिकं पेट्रोलियम इत्येतस्य भण्डारणम् अथ LPG इत्येतस्य आपूर्तिः इत्यादयः महत्त्वपूर्णविषयाः इतोपि सम्मिलिताः सन्ति। केन्द्रीयगृहमन्त्री अमितशाहः अद्य गुजरात यात्रां कुर्यात्। तत्र असौ विभिन्नकार्यक्रमेषु प्रतिभागितां कुर्यात्। गान्धीनगर लोकसभा क्षेत्रस्य विकासकार्याणां च प्रगतेः अपि कुर्यात्। असौ तत्र समीक्षाम्। केन्द्रीय मंत्री अश्विनी वैष्णवः राजस्थानाय अनेकाः विशिष्टपरियोजनाः उपायनी कृतवान्। 100 सेमिकण्डक्टर इति समेत्य 400 कोटिरूप्यकाधिकव्ययस्य विभिन्नपरियोजनानां शिलान्यासं प्रकृत्य ताः असौ राष्ट्राय समर्पितवान्। एतस्मिन् कार्यक्रमे राजस्थानस्य मुख्यमंत्री भजनलाल शर्मा, केन्द्रीय मंत्री च भूपेन्द्र यादवः अपि उपस्थितः आसीत्। कार्यक्रमे केन्द्रीय मंत्री अश्विनी वैष्णवः भूपेन्द्र यादवः देहल्याः रेलभवनात् दृश्य श्रव्य तंत्र माध्यमेन संयुक्तौ अथ मुख्यमंत्री भजनलालः राजस्थानतः दृश्य श्रव्य तंत्र माध्यमेन एव कार्यक्रमे संयुक्तः अभवत्। तावत् केन्द्रीय मंत्री तत्र कार्यक्रमे उक्तवान् यत् विनिर्माणोत्पादने देशेन महती वृद्धिः विहिता अस्ति। देशे पूर्वस्य तुलनायां विनिर्माणोत्पादनस्य वैद्युतः उपकरणानां निर्याते महती वृद्धिः अभवत् इति। इलेक्ट्रॉनिक्स मैन्युफैक्चरिंग में देश ने बहुत बड़ी छलांग लगाई है इन 12 वर्षों में। जहां मात्र 1-2 लाख करोड़ रुपए का मैन्युफैक्चरिंग होता था, आज भारत में 13 लाख करोड़ रुपए का इलेक्ट्रॉनिक्स मैन्युफैक्चरिंग है। 6 गुना वृद्धि हुई है और इलेक्ट्रॉनिक्स के एक्सपोर्ट्स इस पिछले दशक में 11 गुना और बढ़ के अब 4,24,000 करोड़ रुपए के एक्सपोर्ट भारत से इलेक्ट्रॉनिक्स के होने लगे हैं। बहुत बड़ी देश के लिए उपलब्धि है। ब्रिक्स इत्येतस्य समूहस्य अंतर्गतं संजाते विदेशमन्त्रिणाम् उपवेशने ईरान देशस्य विदेशमन्त्री अब्बास अरागची इत्यसौ अपि सम्मिलितः अभवत्। अत्रान्तरे असौ ब्रिक्स मञ्चे भारतस्य सक्रियां भूमिकाम् अथ प्रयासान् श्लाघितवान्। तत्र असौ उक्तवान् यत् भारतेन समं संजातम् इदम् उपवेशनं महत्वपूर्णम् अथ सफलम् अस्ति। पश्चिमेशिया संघर्षस्थिति विषये असौ प्रवदन् अरागची कथितवान् यत् क्षेत्रे एतस्मिन् शान्तये अथ स्थिरतायै नियोजित रणनीतियुतः एव एकमात्रमेव प्रभावी मार्गः अस्ति। तत्र उष्णता तापेन संतप्तेभ्यः तत्प्रकोपं सहमानेभ्यः जनेभ्यः तावत् अस्ति शुभसूचना यत् एतस्मिन् वर्षे दक्षिण पश्चिम मानसून अर्थात् ते ऋतुपराः वाताः याः जून सेप्टेम्बर इति मासयोः मध्ये भारते महत्यः वर्षाः आनयन्ति तद् आगमनं समयतः प्राक् आगन्तुम् अनुमितिः वर्तते। तावत् ऋतुविभागस्य अनुसारं मे मासिकस्य 26 दिनाङ्के केरलं राज्ये दक्षिण पश्चिम मानसून अर्थात्
प्राविड् कालस्य आगमनाय सन्ति समस्तसम्भावनाः। यदि तदनुशनैः शनैः उत्तराभिमुखं वर्धिष्यते, वस्तुतः एतद्धि सामान्यतः केरलं राज्ये जून मासिकस्य 1 दिनाङ्कस्य पार्श्वम् आगच्छति। एतस्य पश्चात् एव उत्तराभिमुखं संवर्ध्य देशस्य विभिन्नभागेषु प्राप्नोति। एवं प्रकारेण ऋतुविभागस्य अनुसारं केरलं राज्ये एतस्मिन् मान्सून् अर्थात् प्राविड् काले सामान्यवर्षाः सद्यः सम्भवन्ति। चीनदेशेन सह संयुक्तराज्यामेरिकादेशस्य विमाननिर्माण्यः बोयिङ्ग् इत्येतस्याः बृहन् विमानव्यापारः सिद्धः इति समुद्घोषितं तावत् ट्रम्प इत्यमुना तावत् चीनदेशः 200 एयरक्राफ्ट इति विमानानि क्रीणीयात्। तत्र अनुक्रमं तावत् संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिना ट्रम्प इत्यनेन अयं सन्धिः समुद्घोषितः अस्ति ऐतिहासिकः। अथ खेलवार्तासु अंडर 17 बॉक्सिंग चैंपियनशिप इति 17 वयोवर्षीयेभ्यः अधः वयोवर्षीयाणां प्रतियोगितायां भारतस्य भद्रं प्रदर्शनम् अभवत्। तावत् तत्र युवमुष्टिक्रीडकेन स्वर्णद्वयं समेत्य 17 पदकानि समर्ज्य स्वाभियानाय विहिता अस्ति इति श्रीः। एतद्वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।